नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी भूटान् राष्ट्रात् अनधिकृतरीत्या करं विना सर्वकारं वञ्चयित्वा कार्यानानि भारतराष्ट्रमानीतवान् इति व्यवहारे सीमाशुल्कविभागेन केरलीय चलच्चित्र तारं श्री दुल्कर् सल्मान् महोदयेन पृष्टः अस्ति। अस्मिन् व्यवहारे च कस्टम्स् अधिकृताः श्री दुल्कर् सल्मान् महोदयस्य 4 कार्यानानि निगृहीतानि सन्ति। ऑपरेशन् न्यूवोर् इति नाम्ना रूपीकृतः कस्टम्स् सङ्घः सगौरवमेव अस्य अन्वेषणे व्यापृतः अस्ति। कोच्चिन् सीमाशुल्कविभागकार्यालये दुल्कर् सल्मान् महोदयम् आनीय 7 होरा समयं पृष्टवान् आसीत्। लक्की भास्कर् इति तेलुगुभाषा चलच्चित्रे अनेन उपयुज्यमानस्य निसान् पेट्रोल् यानं केरळदेशात् अस्य अधीने वर्तमानानि लैंड रोवर् डिफेंडर्, टयोटा लैंड क्रूसियर्, निसान् पेट्रोल् वाहनानि च निगृहीतेषु सन्ति। मलप्पुरं पालक्काड् मण्डलयोः वाहनपञ्जीकरणं 30% ऊनत्वं कथम् अभवत् इति परिशोधनं करिष्यति इति वाहनगतागतमन्त्री श्री CP जॉन् निवेदयति स्म। मलप्पुरं तृश्शूर् पालक्काड् मेखला RTO सङ्घानाम् अवलोकनयोगे एव सः इमं वृत्तान्तं न्यवेदयत्। मलप्पुरं मण्डले अस्मिन् वर्षे वाहन रजिस्ट्रेशन् 30% ऊनत्वं जातमस्ति। पूर्वं 10 लक्षं वाहनानां पञ्जीकरणस्थाने अस्मिन् वर्षे मलप्पुरं मण्डले 7 लक्षं रूपेण ऊनत्वं समभवत्। केरळीयाः अधुना नागाल्याण्ड् राज्यादेव वाहनपञ्जीकरणं कुर्वन्ति। एषः विरुद्ध्य नूतन निर्णयः प्राबल्ये भविष्यति इति सः प्रास्थौत्। केरळराज्ये उत्तमवाहनचालक सम्प्रदायः आविष्कर्तुं यत्नः करिष्यति। वाहनकर्मकराणां कर्मभारं लघूकर्तुं यत्नं करोति इति च सः प्रस्तौति स्म। प्रतिवर्षं मोटर् सर्वकारविभागः केरळसर्वकारं प्रति माकीं 400-700 कोटि रूप्यकाणि ददाति। अस्यां संख्यायां च ईषत् शतमिदं व्ययीकृत्य वाहनमेखला परिष्करणानि सज्जीकरिष्यति इति सः प्रास्थौत्। धन्यवादः।